श्रीकणकधारास्तोत्रम् अङ्गं हरेः पुलगभूषणमाच्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विपूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुक्ता मुहुर्विदधती वदने मुरारे प्रेमत्रभाप्रणहिदाणि गदागदानि मालादृशोर्मधुगरीव महोद्भले या सामे श्रियं दिशदु सागरसम्भवायाः आमीलिदाक्षमधिगम्य मुदामुकुन्तम् आनन्दगन्धमणिमेक्षमणङ्गदन्त्रम् आकेकरस्थितगणिनिगभक्ष्मणेत्रम् ಭೂತ್ಯೈ ಭೇನ್ಮ ಭುಜಂಗಚನಾ ಬಾಹ್ವಂದರೆ ಮಧುಜಿದಸ್ರಿತ ಕೌಸ್ತುಬೇಯ ಹಾರಾವಲೀವ ಹರಿನೀಲಮೀ ವಿಭಾತಿ ಕಾಮಪ್ರಗವಧೋ ಅಭಿ ಕಡಾಕ್ಷ ಕಲ್ಯಾಣವಹುದು ಮೇ ಕಮಲಯ ಕಾಳಾಂಬು ದಾಳಿ ಲಿರಸಿ ಕೈಡಬಾರೇ ಧಾರಾಧರೆ ಸ್ಪೃದಿಯ ದಡಿದನ माधुस्समस्तजगदां महनीयमूर्तिः भद्राणि मे दिशदु भार्गवनन्दनायाः प्राप्तं पतं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमादिनि मन्मदेन मय्यापदे दधिहमन्त्रमीक्षणार्थं मन्दालसं च मगरालयकण्यकायाः विश्वामरेन्द्रपदविभ्रमधाणदक्षम् आनन्दहेतुरधिकं मुरविद्विशोऽभि ईषन्निषीदधु मईक्षणमीक्षणार्थम् इन्दिवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमदयोभि ययादयात्र दृष्ट्या त्रिविष्टभपदं सुलभं लभं दे दृष्टिभ्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृशीष्टमम पुष्करविष्टरायाः दत्या दयानुभवनो द्रविनाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीयसिरायधूरं नारायणप्रणयनी देति गरुडत्वज सुन्दरीति सागम्बरीति ससिशेखर वल्लभेति सशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिसुसंस्थिताय तस्यै नमस्तु गुरोस्तरुण्यै சுத்தியை நமஸ்துகல பிரசூரம ரமணீயர்னவ சை நமக்கு சதபத்தனேத்தயை புஷ்யை நமோஸ் புருஷோத்தமல் நமோஸ் நாழீகனாய நமோஸ் துோதன்மூமியை நமோஸ் சோமாசோதராய நமோஸ் நாராயணவல் नमोस्तु हेमाम्बुजपीटिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयाभरायै नमोस्तु सारङ्गायुधवल्लभायै नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्म्यै कमलालयायै नमोस्तु दामोदरवल्लभायै नमोस्तु गान्त्यै कमलेक्षणायै नमोस्तु भूत्यै भुवनप्रसूद्यै नमोस्तु देवादिभि अर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्बत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यधानविभवानि सरोरुहाक्षि द्वद्वन्दनानि दुरिधा हरणोत्यदानि मामेव मादरणिसं कलयन्नुमान्ये यत्कडाक्षसमुभासनाविधिः सेवकस्य सम्पतः सन्दनोत्तिवचनाङ्गमानसै त्वां हृदयेश्वरीं भजे निलये सरोजहस्ते तवलतमां सुगगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूदिगरिप्रसीदमह्यं दिग्गस्तिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारु विमलचारुजलाप्लुताङ्गीं प्रातर्नमामि जगदां जननीमसेक्ष लोकाधिनादगृहिणीमृताप्तिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनां प्रथमं पात्रमकृत्रिमं दयायाः स्त्वन्दिये स्तुतीपि रमीपिरन्वहं त्रयीमयीं त्रिभुवनमादरं रमां गुणादिका गुरुधरभाग्यभागिनः भवन्ति ते भाविदाक्षयाः